उमासहस्रं द्वादशस्तबकम्। शर्वधैर्यगुणशातशस्त्रिका शम्बरारी जयकेतुपट्टिका मन्दहासकलिका मदापदं पर्वतेन्द्रदुहितुः व्यपोहतु मुक्तभोगिकटकेन पाणिना मुग्धगात्री परिगृह्यते करम् एकदा शशिकिशोरशेखरः सञ्चचार रजताद्रिभूमिषु तस्य तत्र परितः परिभ्रमन् वल्लभां वकुलपुष्पचुम्बिनीं पार्वती त्वदलकोपमद्युतिः चञ्चरीकतरुणो मनोधुनोत् प्रेयसीं चपलचारुलोचनाम् उल्लिखन् वपुषि शृङ्गकोटिना तद्विलोकितनिभैर्विलोकितैः दुर्जटे रमदयन् मनोमृगः मञ्जुकुञ्जभवनानि मालती पुष्परेणुसुरभिसमीरणः पेशलाचपिकपालकाकली मोहमीश्वरी हरस्यते निरे अघ्रतकुसुमशोभितालताः पाशतस्त्वम् अगपालबालिके सर्वतो मदनशिञ्जिनी ध्वनिर्धीरता कदमिवास्य वर्तताम् कीरकूजितसमाकुले वने शम्भुमम्ब तव पार्श्ववर्तिनम् आजघानमकरध्वजः शरैः अर्दयन्ति अवसरे हि शत्रवः ताडितो मकरकेतुना शरैः अंसदेशमवलम्ब्य पाणिना एकहायनकुरङ्गलोचनां त्वामिदं किल जगाद शङ्करः काकली कलकलं करो त्यसो बालचोतमधिरुह्य कोकिला वाचमुद्गिरसरोजलोचने गर्वमुन्नतमियं विमुञ्चतु फुल्लकुण्डमकरन्दवाहिनः मल्लिका मुकुलधूलिधारिणः कम्पयन्ति शिशवः समीरणाः पल्लवानि हृदयं च तन्विमे वर्णनेन हृतचक्षुषः श्रियः सुप्रसन्नमधुराकृतीनि ते अङ्गकानि दयिते भजेर्बकः स्वेदबिन्दुहरणेन वानिलः तावदेव मम चेतसः मुदे बर्हमेतदनगाङ्गि बर्हिणः यावदक्षिपदमेष विश्लदः गाहतेन कबरीभरस्तव राघवानदर एषः सन्ततं निर्मलद्विजसमीपवर्त्यपि एभिरस्य सहवासतः प्रियेणेषदप्यपगतो निजगुणः चक्षुषा सुदति ते सगोत्रता कैरवैर्निशिदिने कुशेषैः कश्यपैरपि वसिष्ठबान्धवैः भूसुपर्वण इव द्विगोत्रिणः अल्पयाप्यतिसमर्दया स्मितज्योत्स्नया गगनगं हरत्तमः केवलं सुवचनामृतं किरचन्द्रबिम्बम् अतुषारमाननम् नित्यमब्जमुखिते परस्परश्लिष्टम् अश्लदपटीकुटीरगं शर्वरीभयविवर्जितं स्थलीचक्रवाकमिथुनं कुचद्वयं लालनीयमयि देवमौलिभिः कोमलं चरणपल्लवद्वयं कच्चिदद्रिपुरुहूतपुत्रिके नस्तलीतुदति कर्कशातव एवमादिवदति त्रिलोचने
त्वन्मुखे लसति मौनमुद्रया आततान जलचारिकेतनः नर्तनं नगमहेन्द्रबालिके देवि ते पुरजितावतंसितः पारिजातकुसुमस्रजाकचः मानसं पुरजितो मुनाहृतं स्मर्यते क्व मलिनात्मना कृतम् ब्रह्मचर्यनियमात् अदञ्चला नायिका यदि लुलायमर्दिनी नायकश्च सुमबाणसूदनः वेदकोरतिरहस्यमेतयोः लोचनोत्सवविधौ विशारदे वारिदावरणदोषवर्जिते मर्दयत्यपि न भोगतं तमः श्यामिकारहितसुन्दराकृतौ भाति शीतकिरणस्तनन्दये प्राणनायकजटाकुटीजुषी शुभ्रपर्वततटे शुभाङ्गीते सम्मदाय न बभूव कानिशा सन्तु भूषणसुधांशो दीधिति व्यक्तमुग्धमुखशोभयोर्मितः तानि तानि गिरिजागिरीशयोः क्रीडितानि जगतो विभूतये मोदकादनपरस्य सृष्टये क्रीडितं जननि वां किमप्यभूत् शक्तिवृत्तनयरत्नजन्मने किञ्चिदीश्वरी बभूव खेलनम् माधुरीरसपरिप्लुताः इमा काव्यकण्ठविदुषोरधोद्धताः आददत्वचलनादनन्दिनी मानसे कमपि मोदमुत्तमम् श्री उमये नमः श्री उमये नमः श्री उमये नमः।